శ్రీవారి చానల్ ప్రేక్షక మహాశైలకు స్వాగతం శ్రీ షిర్డి సాయినాథ అష్టోత్తర శత్రామావళి శ్రీకృష్ణ శివమారుత్యాది ॐ शेष नमः ॐ गोदावरितटशिर्डिवासिने नमः ॐ भक्तहृदालयाय नमः ॐ सर्वहृन्निलयाय नमः भूतवासाय नमः ॐ भूतभविष्यद्भाववर्जिताय नमः ॐ कालातीताय नमः ॐ कालाय नमः ॐ कालकालाय नमः दर्पदमनाय नमः ॐ मृत्युञ्जयाय नमः ॐ अमर्त्याय नमः ॐ मर्त्याभयप्रदाय नमः ॐ जीवाधाराय नमः सर्वाधाराय नमः ॐ भक्तावनसमर्थाय नमः ॐ भक्तावनप्रतिज्ञाय नमः ॐ अन्नवस्त्रधाय नमः आरोग्यक्षेमदाय नमः ॐ धनमाङ्गल्यप्रदाय नमः ॐ बुद्धिसिद्धिप्रदाय नमः ॐ पुत्रमित्रकळत्रबन्धुदाय नमः ॐ योगक्षेमवहाय नमः ॐ आपद्बान्धवाय नमः ॐ मार्गबन्धवे नमः ॐ भुक्तिमुक्तिस्वर्गापवर्गदाय नमः ॐ प्रियाय नमः ॐ प्रीतिवर्धनाय नमः ॐ अन्तर्यामिने नमः ॐ सच्चिदात्मने नमः ॐ नित्यानन्दाय नमः परमसुखदाय नमः ॐ परमेश्वराय नमः ॐ परब्रह्मणे नमः ॐ परमात्मने नमः ॐ ज्ञानस्वरूपिणे नमः जगत पित्रे नमः ॐ भक्तानां मातृदातृपितामहाय नमः ॐ भक्ताभयप्रदाय नमः ॐ भक्तपराधीनाय नमः ॐ भक्तानुग्रहकराय नमः ॐ शरनागतवत्सलाय नमः ॐ भक्तिशक्तिप्रदाय नमः ॐ ज्ञानवैराग्यप्रदाय नमः दाय नमः ॐ वासना संशयहृदयवासनाक्षेकराय नमः ॐ भेदकाय नमः ॐ कर्मध्वंसिने नमः ॐ शुद्धसत्त्वस्थिताय नमः ॐ गुणातीतगुणात्मने नमः ॐ अनन्तकल्याणगुणाय नमः ॐ अमितपराक्रमाय नमः ॐ जैने नमः दुर्दर्शक्षोभ्याय नमः ॐ अपराजिताय नमः ॐ त्रिलोकेषु अविगातगतये नमः ॐ अशक्यरहिताय नमः ॐ सर्वशक्तिरूपाय नमः ॐ रूपसुन्दराय नमः ॐ सुलोचनाय नमः ॐ बहुरूपविश्वमूर्तये नमः ॐ अरूप अव्यक्ताय नमः ॐ अचिन्त्याय नमः सूक्ष्माय नमः ॐ सर्वान्तर्यामिने नमः ॐ मनोवागतीताय नमः ॐ प्रेममूर्तये नमः ॐ सुलभदुर्लभाय नमः असहाय सहायाय नमः ॐ अनाधनादीनबान्धवे नमः ॐ सर्वभारभृते नमः ॐ अकर्मानेककर्मसुकर्मिणे नमः ॐ पुण्यश्रवणकीर्तनाय नमः ॐ तीर्थाय नमः ॐ वासुदेवाय नमः ॐ शताङ्गतये नमः ॐ सत्परायणाय नमः लोकनाथाय नमः ॐ पावनानघाय नमः ॐ अमृतांशवे नमः ॐ भास्करप्रभाय नमः ॐ ब्रह्मचर्यतपश्चर्यादि सुव्रताय नमः ॐ सत्यधर्मपरायणाय नमः ॐ सिद्धेश्वराय नमः ॐ सिद्धसङ्कल्य नमः ॐ योगेश्वराय नमः ॐ भगवते नमः ॐ भक्तवत्सलाय नमः सत्पुरुषाय नमः ॐ पुरुषोत्तमाय नमः ॐ सत्यतत्त्वबोधकाय नमः ॐ कामदिषड्वैरिध्वंसिने नमः ॐ अम्बेदानन्दानुभवप्रदाय नमः ॐ समसर्वमतसम्मताय नमः ॐ श्रीदक्षिणामूर्तये नमः ॐ श्रीवेङ्कटेशरमणाय नमः ॐ अद्भुतानन्तचर्याय नमः ॐ प्रपन्नार्तिहराय नमः ॐ संसार संसारसर्वदुःखक्षयकराय नमः ॐ सर्ववित् सर्वतो मुखाय नमः ॐ सर्वान्तर्बहिस्थिताय नमः ॐ सर्वमङ्गलकराय नमः